ॐ श्री गुरुभ्यो नमः। हरिः ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। अथ श्रीमन्नारायणीयं ध्यानम्। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् एकादशस्कन्धपरिच्छेदः। एकनवतितमं दशकं भक्तिस्वरूपवर्णनम्। श्रीकृष्णत्वत्पदोपासनमभयतमं बद्धमिथ्यार्थदृष्टेः मर्त्यस्यार्तस्य मन्ये व्यपसरति भयैयेन सर्वात्मनैव यत्तावत् त्वत्प्रणीतानिह भजनविधिनास्थितो मोहमार्गे धावन्नप्यावृताक्षस्खलति न कुहचिद्देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदहि यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि जात्यापीह स्वपाकस्त्वयि निहितमनः कर्म वागिन्द्रियार्थप्राणो विश्वं पुनीते न तु विमुखमनास्त्वत्पदाद्विप्रवर्यः भीतिर्नाम द्वितीयाद्भवति ननु मनः कल्पितं च द्वितीयम् तेनैक्याभ्यासशीलो हृदयमिह यथा शक्तिबुद्ध्या निरुन्ध्याम् माया विद्धेतु तस्मिन् पुनरपि न तथा भाति मायाधिनाथम् त्वां भक्त्या महत्या सततमनुभजन्नीश भीतिं विजाह्याम् भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रियैव जगति श्रीमतां सङ्गमेन तत्सङ्गो देवभूयान् मम खलु सततं तन्मुखादुन्निषद्भिः त्वन्माहात्म्यप्रकारैर्भवति च सुदृढा भक्तिरुद्धूतपापा श्रेयो मार्गेषु भक्तावधिकबहुमतिर्जन्म कर्माणि भूयः गायन् क्षेमाणि नामान्यपि तदुभयतः प्रद्रुतं प्रद्रुतात्मा उद्यद्धासः कदाचित् कुहचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन् नयि कुरु करुणाल्लोकबाह्यश्चर्येयम् भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमतिस्त्वन्मयान्यानमानि त्वत्सेयाया त्वत्सेवायां हि सिद्ध्येन्मम तव कृपया भक्तिदार्ढ्यौ विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदौ विनैव
नो मुह्यन् क्षुद्रङ्गदाद्यैर्भवसरणिभवैस्त्वन्निलीनाशयत्वात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदादप्रकम्पः इष्टानिष्टेषु तुष्टिव्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्त्वन्नखेन्दोरधिकशिशिरितेनात्मना सञ्चरेयम् भूतेष्वेषु त्वदैक्यस्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपा द्वित्सु भूयादुपेक्षा अर्चायां वा समर्चा कुतुकमरुतरश्रद्धया वर्धतां मे त्वत्संसेवी तथा पितृतमुपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाध्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावलिविवशगतीन् दुःखजाले क्षिपन्ति त्वन्मायामाभिभून्मामयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेत्यवददयि विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्तुष्वलमुदितविवेकोऽहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथाद्युद्भवद्भक्तिभूमा मायामेनान्तरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान् इति श्रीमन्नारायणीये भक्तिस्वरूपवर्णनं नाम एकनवतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्विनवतितमं दशकं कर्ममिश्रभक्तिस्वरूपवर्णनं वेदैः सर्वाणि कर्माण्यफलपरतया वर्णितानीति बुद्ध्वा तानि त्वयि अर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीश मा भूद्वेदैर्निषिद्धे कुहचिदपि मनः कर्मवाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पये चित्प्रकाशे यस्त्वन्यः कर्मयोगस्तव भजनमयस्तत्र चाभीष्टमूर्तिम् हृद्यां सत्त्वैकरूपान् दृशदि हृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैरपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदधदयि विभो त्वत्प्रसादं भजेयम् स्त्रीशूद्रास्त्वत्कथादिश्रवणविरहिताः सतान्ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनशो हन्तशोचाम्यशान्तान् वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तः दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृथा माम् पापोऽयं कृष्णरामेत्यभिलपति निजं गूहितुं दुश्चरित्रम् निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि
भ्राता मे वन्ध्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतिं स्तादृशं मा कृथा माम् श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्स्रुवाद्यङ्कितमरुणतनुं यजन्ते सेवन्ते तन्त्रमार्गैर्विलसदरिद सेवन्ते तन्त्रमार्गैर्विलसदरिगदन् श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैरिह कलिसमये मनुषास्त्वां भजन्ते सोऽयं काले यकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यन् निर्यत्नैरेव मार्गैरखिलदनचिरात् त्वत्प्रसादं भजन्ते जातास्त्रेता कृतादावपि हि किल कलौ सम्भवं कामयन्ते दैवात् तत्रैव जातान् विषयविशरसैर्मा विभो वञ्चयास्मान् भक्तास्त्व भक्तास्तावत् कलौ स्युर्द्रमिलभुवि ततो भूरिशस्तत्र चोच्चैः कावेरीं ताम्रपर्णीमनु किल कृतमालां च पुण्यां प्रतीचीम् हा मामप्येतदन्तर्भवमपि च विभो किञ्चिदञ्चद्रसन् त्वय्याशापाशैर्निबध्य भ्रमय न भगवन् पूरयत्वन्निषेवाम् दृष्ट्वा धर्मद्रुहन्तं कलिमपकरुणम् प्राङ्महीक्षित्परीक्षिद्धन्तो व्याकृष्टखड्गोऽपि न विनिहतवान् सारवेदी गुणांशात् त्वत्सेवाद्याशु सिद्ध्येदसदिह न तथा त्वत्परे चैष भीरुः यत्तु प्रागेव रोगाधिभिरपहरते तत्र हा शिक्षयैनं गङ्गा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नामवर्णाः एतान्यष्टाप्ययत्नान्ययि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिदधुर्ऋषयस्तेषु मां सज्जयेथाः देवर्षीणां पितॄणामपि न पुनर्ऋणी किङ्करो वास भूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नौ विकर्माप्यखिलमपु तस्योत्पन्नौ विकर्माप्यखिलमपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोत्थतापान् पवनपुरपतेरुन्धि भक्तिं प्रणीयाः इति श्रीमन्नारायणीये कर्ममिश्रभक्तिस्वरूपवर्णनं नाम 92तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 93तमं दशकं पञ्चविंशतेर्गुरुभ्यः शिक्षणीयस्य वर्णनम् बन्धुस्नेहं विजह्यान्तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासं नानात्वाद् नानात्वाद्भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेधो वा कथन्तौ त्वयि निहितमतेर्वीतवैः
रम्यबुद्धेः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्जनिर्दुर्लभैव तत्राप्यात्म तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुर्यस्त्वन्यस्तचेताः तापोच्छित्तेरुपायं स्मरति स हि सुहृत्स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते क इव न हि गुरुर्लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिर्न हि चलति ततस्त्वत्क्षमां शिक्षयेयम् गृह्णीयामीश तद्विषयपरिचयेऽप्यप्रसक्तिं व्याप्तत्वं चात्मनो मे गगनगुरुवशाद् भातु निर्लेपता च स्वच्छस्यां पावनोऽहं मधुरौदकवद्वह्नि वन्मास्म गृह्णां सर्वाण्येनोऽपि दोषन्तरुषु तमिव मां सर्वभूतेष्ववेयाम् पुष्टिर्नष्टिः कलानां शशिन इव तनोर्नात्मनोऽस्तीति विद्यां तोया दिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात् स्नेहाद्व्याधास्तपुत्रव्यसनमृतकपोतायितो मास्म भूवम् प्राप्तं प्राश्नन् सहेयक्षुधमपि शयुवत् सिन्धुवत्स्यामगाधः मापप्तन् मापत् मापप्तञ्योषिदादौ शिखिनिशलभवत् भृङ्गवत्सारभागी भूयासं किन्तु तद्वत् धनचयनवशान् मामीश प्रणेशम् मा बध्यासन्तरुण्या गज इव वशया नार्जयेयन्दधनौघम् हर्तान्यस्तं हि माध्वीहर इव मृगवन्नामुपङ्ग्राम्यगीतैः नात्यासज्जये नात्यासज्जेयभोज्ये झष इव पडिशे पिङ्गलावन्निराशः सुप्यां भर्तव्ययोगात् कुरल इव विभो सामिषोऽन्यैर्न हन्यै वर्तेयत्यक्तमानः सुखमतिशिशुवन्निस्सहायश्चरेयम् कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषु कृतिवक्ष्माभृतायानघोषम् गेहेष्वन्यप्रणीतेष्वहिरिव निवसान्यतुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयाम् त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् विट्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते सञ्चिन्त्यमानो मम बहुरुजा पीडितोऽयं विशेषात् हि मे देहमोहन त्यज पवनपुराधीश यत्प्रेम हेतोः गेहे वित्ते कलत्रादिषु च विवशितास्त्वत्पदं विस्मरन्ति
सोऽहं वह्ने शृणु वा परमिह परतः साम्प्रतं साक्षिकर्णत्वग्रीवाद्या विकर्षन्त्यवशमत इतः कोऽपि न त्वत्पदाब्जे दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं दृढिष्ठां कुरु तव पदपङ्केरुहे पङ्कजाक्ष नूनं नानाभवान्ते समधिगतममुं मुक्तिदं विप्रदेहं क्षुद्रेहाहन्त मामाक्षिपविषयरसे पाहि मां मारुतेश इति श्रीमन्नारायणीये पञ्चविंशतेर्गुरुभ्यः शिक्षणीयस्य वर्णनं नाम 93तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ 94तमं दशकं तत्त्वज्ञानोत्पत्तिप्रकारवर्णनम् शुद्धा निष्कामधर्मैः प्रवरगुरुगिरा तत्स्वरूपं परन्ते शुद्धं देहेन्द्रियादिव्यपगतमखिलव्याप्तमावेदयन्ते नानात्वस्थौल्यकार्ष्यादितुगुणजवपुः सङ्गतो ध्यासितन्ते मन्ये दारुप्रभेदेष्विव महदनुपादीप्तता तथा शान्ततादि आचार्याख्याधरस्तारणिसमनुनिलच्छिष्य रूपोत्तरारण्यावेधोद्भासितेन स्फुटतरपरिमूढाग्निना दह्यमाने कर्माणि तत्कृततनुभुवनभ्रान्तिकान्तारपूरे दाह्याभावेन विद्या शिखिनि च विरते त्वन्मयी खल्ववस्था एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरुपायः नैकान्तात्यन्तिकास्ते कृषिवदगदषाड्गुण्यषट्कर्मयोगाः दुर्वैर्कल्यैरकल्या अपि निगमपथास्तत्फलान्यप्यवाप्ताः मत्तास्त्वां विस्मरन्तः प्रसजति पतने यात्यनन्तान् विषादान् त्वल्लोकाद्यन्नलोकः क्वनु भयरहितो यत्पराधत्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसति पद्मभूः पद्मनाभ एवं भावे त्वधर्मार्जितबहुतमसां का नारकाणां तन्मे त्वञ्छिन्धि बन्धं वरद कृपणबन्धो कृपापूरसिन्धो याथार्थ्यात्वन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवती च भिदा तावदेकः भुङ्क्ते देहद्रुमस्थो विषयफलरसान्नादो निर्व्यथात्मा जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरे तन्नामा शुद्धबुद्धेर्न च लघुमनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णो कृषीष्ठास्त्वयि कृतसकलप्रार्पणं भक्तिभारं येन स्यामंशु किञ्चित् गुरुवचनमिलत्वत्प्रबोधस्त्वदात्मा सप्तब्रह्मण्यपीह प्रयतितमानसस्त्वान्
त्वां न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिम् यस्यां विश्वाभिरामाः सकलमलहरा दिव्यलीलावताराः सच्चित्सान्द्रं च रूपं तव न निगदितं तां च वाचं प्रियासम् यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन्यैवं चानन्यभावस्त्वदनु भज न मेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रिप्रियजनसदसान् दर्शनस्पर्शनादिः भूयान्मे भूयान्मे त्वत्तपूजानतिनुतिगुणकर्मानुकीर्त्यादरोऽपि यद्यल्लभ्येत तत्तव समुपहृतं देवदासोऽस्मि तेऽहम् त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्मनिर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसितचतुर्बाहुरा बाहुमाराधये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः ऐक्यन्ते दानहोमव्रतनियमतपःसाङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय वरददान् कृष्णवातालयेश इति श्रीमन्नारायणीये तत्त्वज्ञानोत्पत्तिप्रकारवर्णनं नाम चतुर्नवतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चनवतितमं दशकं ध्यानयोगः कैवल्यसिद्धिप्रकारवर्णनम् आदौ हैरण्यगर्भीं तनुमविकलजीवात्मिकामास्थितस्त्वं जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विश्वयोने तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन छित्त्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव तत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिस्ततमसि रजसि प्रोद्यते दुर्निवारा चित्तं तावत् गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिः शरणमिति भवान् हंसरूपी न्यगादीत् सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च शान्ता विधगतयः कृष्ण तेभ्यो भवेयुः त्वञ्चाचख्यात सख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मतः केन वा स्यात् त्वद्भक्त्या तुष्टबुद्धेः सुखमिह च चरतो विच्युताशस्य चाशाः सर्वास्युः सौख्यमेयस्तलिलकुहरकस्येव तोयैकमय्यः सोऽयं खल्विन्द्रलोकं कमलजभवनैयोगसिद्धीश्च हृत्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रियाशान्तिहेतोः
भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चं त्वद्भक्त्योऽघे तथैव प्रदहति दुरितं दुर्मतः त्वेन्द्रियाणां चित्तार्द्रीभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुद्धये कथं वा किमु बहुतपसा विद्यया वीतभक्तेः त्वद्गाथास्वादसिद्धाञ्जनसततमरीमृज्यमानोऽयमात्मा चक्षुर्वत्तः सूक्ष्मम् भजति न तु यत्तथाभ्यस्तया तर्ककोट्या ध्यानन्ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्षपूरकाद्यैर्जितपवनपथश्चित्तपद्मन्त्ववाञ्छम् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलजलधरश्यामलं कोमलाङ्गम् आनीलक्ष्णकेशञ्ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दाद्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामं श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमं भोरुहललितपदं भावयेऽहं भवन्तं सर्वाङ्गेष्वङ्गरङ्गकुतुकमिति मुहुर्धारयन्नीशचित्तम् तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं चेतः परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चित्तयेयं मुहुरिति संसारोभयो भवेयम् इत्थं त्वध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्ध्य सिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेर्युर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहमिमखिलमिदन्नाद्रिये कामयेऽहम् त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात् इति श्रीमन्नारायणीये कैवल्यसिद्धिप्रकारवर्णनं नाम पञ्चनवतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षण्णवतितमं दशकं भगवद्विभूतिवर्णनं त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन्नक्षराणामकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणा वैनतेयः नागानामस्यनन्तः सुरसरिदपि च स्रोतसा विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थः भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव
त्वञ्जीवस्त्वं प्रधानै यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्तास्फूर्तिप्रियत्वात्मकमखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत्प्रापकं तत्र तावत् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगस्त्वयि विनिहितो ये तु नास्त्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च धृतरसा भक्तियोगो यमीषाम् ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन्नाकगो नारको वा आविष्टं मां तु दैवाद् भवजलनिधि पोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेथाः अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः क्लिश्यन्तेऽतीव सिद्धिं बहुतरजनुषामन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृद्यस्त्वरितमयि भवत् प्रापको वर्धतां मे ज्ञानायैवातियत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे त्वध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः ध्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपाचारुताभ्यां निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातश्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजंस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मंक्षुलङ्क्ष्यन्ति सङ्गाः कश्चित् क्लेशार्जितार्थक्षयविमलमतिर्मुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहाभावः चेतो मे दुःखहेतुस्तदिह गुणगणं भावयत् सर्वकारीत्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् आइलः प्रागुर्वशीं प्रत्यतिविवशमनाः सेवमानश्चिरन्ताम् गाढं निर्विद्य भूयो युवतिसुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तत्त्वदुद्धूतसङ्गं भक्तोत्तं सङ्क्रियामां पवनपुरपते हन्त मे रुन्धिरोगान् इति श्रीमन्नारायणीये भगवद्विभूतिवर्णनं नाम षण्णवतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तनवतितमं दशकम् उत्तमभक्तिप्रार्थनावर्णनम्। त्रैगुण्याद्भिन्नरूपं भवति हि भुवने हीनमध्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः तत्क्षेत्रत्वन्निषेवादितु यदिह पुनस्त्वत्परं तत्तु सर्वं प्राहुर्नैगुण्यनिष्ठं तदनुभजनतो
मंक्षुसिद्धो भवेयम् त्वय्येव न्यस्तच्चित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थम् त्वद्भक्तैः सेव्यमानान् विचरितचरान् श्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमानस्पर्धासूयादि दोषः सततमखिलभूतेषु सम्पूजये त्वाम् त्वद्भावो यावदेषु स्फुरति न विशदन् तावदेवं ह्युपास्तिं कुर्वन्नैकात्म्यबोधे झटिति विकसितत्वन्मयोऽहञ्चरेयं त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम् तञ्चैनं भक्तियोगान् दृढयितुमयि मे साध्यमारोग्यमायुः दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धं मार्कण्डेयो हि पूर्वं गणकनिगदितद्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव द्रावयामास मृत्युम् मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्परः पुष्पभद्रातीरे निन्ये तपस्यन्नकुलसुखरतिष्ठत् मन्वन्तराणि देवेन्द्रः सप्तमस्तं सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैर्न तु पुनरशकत्वज्जनन् निर्जयेत्कः प्रीत्या नारायणाख्यस्त्वमथ नरसखः प्राप्तवानस्य पार्श्वम् तुष्ट्या तोष्टूयमानः स तु विविधवरैर्लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनर्वृणोद्भक्तितृप्तान्तरात्मा माया दुःखानभिज्ञस्तदपि मृगयते नूनमाश्चर्यहेतोः याते त्वय्याशु वाताकुलजलदगलत्तोयपूर्णातिगोणत्सप्तार्णो राशिमग्ने जगति स तु जले सम्भ्रमन् वर्षकोटिः दीनः प्रैक्षिष्टदूरे वटदलशयनं कञ्चिदाश्चर्यपालम् त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकम् दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतस्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टपौघम् भूयोऽपि श्वासवातैर्बहिरनुपतितो वीक्षतस्त्वत्कटाक्षैः मोदादाश्लेष्टुकामस्त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासि गौर्या सार्धं तदग्रे पुरभिदथ गतस्त्वत्प्रियप्रेक्षणार्थी सिद्धानेवास्य दत्त्वा स्वयमयमजरामृत्युतादीन् गतोऽभूत् एवं त्वत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मूर्तित्रय्यात्मकस्त्वन्ननु सकलनियन्तेति सुव्यक्तमासीत् त्र्यंशेऽस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिराणि तेभ्योऽप्यूर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणं कस्यपि पशुपकुले शुद्धसत्त्वैकरूपी
सच्चित् ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगा इति श्रीमन्नारायणीये उत्तमभक्तिप्रार्थनावर्णनं नाम सप्तनवतितमं दशकं समाप्तम्। इति एकादशस्कन्धपरिच्छेदः समाप्तम्। नारायणाखिलगुरो भगवन् नमस्ते। नारायणाखिलगुरो भगवन् नमस्ते। Over Bhagini. Yes, Bhagini, finished complete. धन्यवाद भगिनी.